दशमस्कन्धः अथ पञ्चाशीतितमोऽध्यायः 85th chapter रागं नादनामक्रिया। श्रीबादरायणिरुवाच अतैकदात्मजौ प्राप्तौ कृतपादाभिवन्दनौ वसुदेवोऽभिनन्द्याः प्रीत्या सङ्कर्षणाच्युतौ मुनीनां सवचः श्रुत्वा पुत्रयोर्धामसूचकम् तद्वीर्यैः जातविश्रम्भः परिभाष्याभ्यभाषत कृष्ण कृष्णा महायोगिन् सङ्कर्षण सनातन जाने वामस्य तत्साक्षात् प्रधानपुरुषौ परौ यत्र येन यतो यस्य यस्मै यद्यद्यथा यदा स्यात् इदं भगवान् साक्षात् प्रधानपुरुषेश्वरः एतन्नानाविधं विश्वम् आत्मसृष्टमदोक्षज आत्मनानुप्रविश्यात्मन् प्राणो जीवो बिभर्ष्यतः प्राणादीना विश्वसृजां शक्तयो याः परस्यताः पारतन्त्र्यात् वै सादृश्यात् द्वयोश्चेष्टैव चेष्टता कान्तिः तेजप्रभा सत्ता चन्द्राग्न्यर्का कक्षविद्युता यत्स्थैर्यं भूभृता भूमेः वृत्तिर्गन्धोऽर्थतो भवान् तर्पणं प्राणनम् अपां देवत्वं ताश्च तद्रसः ओजस्सहो बलं चेष्टा गतिर्वायोस्तवेश्वर दिशां त्वम् अवकाशोऽसि दिशक्कं स्फोट आश्रयः नादो वर्णस्तु ओङ्कार आकृतीनां पृथक्कृतिः इन्द्रियं तु इन्द्रियाणां त्वं देवास्य तदनुग्रहः अवबोधो भवान् बुद्धेः जीवस्यानुस्मृतिः सति भूतानामसि भूतादिः इन्द्रियाणां च तैजसः वैकारिको विकल्पानां प्रधानं अनुशायिना नश्वरेषु इह भावेषु तदसि त्वम् अनश्वरम् यथा द्रव्यविकारेषु द्रव्यमात्रं निरूपितम् सत्त्वं रजस्तमैति गुणाः तद्वृत्तयश्च वृत्तयश्च याः त्वय्यद्धा ब्रह्मणि परे कल्पिता योगमायया तस्मान् सन्त्यमी भावा यर्हि त्वयि विकल्पिताः त्वं चामीषु विकारेषु यन्यदा व्यावहारिकः गुणप्रवाह एतस्मिन् अमुदास्तु अखिलात्मनः गतिं सूक्ष्मामबोधेन संसरन्तीह कर्मभिः यदृच्छया नृतां प्राप्य सुकल्पाम् इह दुर्लभाम् स्वार्थे प्रमत्तस्य वयो गतं तन्नाययेश्वर असौ अहं ममैवैते देहे चास्यान्वयादिषु स्नेहपाशे निबध्नाति भवान् सर्वमिदं जगत् युवाननः सुतौ साक्षात् प्रधानपुरुषेश्वरो भूभारक्षत्रचपनवतीर्णो तथातः तत्ते गतोऽस्मि यरणमध्यपदारविन्दम् आपन्न संश्रितव्यापमार्तबन्धो एतावत् अननिन्द्रियतालालांसेन मर्त्यात्मदृक्त्वयि परे यदपत्य बुद्धिः स्तूतिगृहेण कुजकाद भवानजूनो सञ्जक्य इत्यनुयुगं च दन्नगुप्त्ये नानातनुर्गगणवद् विददज्जः आसीको वेद भूम्न उरुगाय विभूतिमायाम् श्रीशुकोवाच आकर्ण्य इत्थं पितुर्वाक्यं भगवान् सत्त्वदर्शवः प्रत्याह प्रशयानम्रः प्रहसंश्लक्ष्णया गिरा श्रीभगवानुवाच वचो वः समवेतार्थं तादैतत् उपमन्महे यन्नः पुत्रान् समुद्दिश्य तत्त्वग्राम उदाहृतः अहं यूयं वसौवार्य इमे च द्वारकौकसः सर्वेऽपि एवं यदुस्वेष्ट विमृश्याः सचराचरम् आत्मा ह्येकः स्वयं ज्योतिः नित्योऽन्यो निर्गुणो गुणैः आत्मसृष्टैः तत्कृतेषु भूतेषु बहुदेयते कं वायुज्योतिरापो भूः तत्कृतेषु यथाशयम् आविस्तिरोऽल्पभूर्येको नानात्वं यात्यसौ अपि श्रीशुकौवाच एवं भगवता राजन् वसुदेव उदाहृतं श्रुत्वा विनष्टनानाधीः तुष्टिं प्रीतमनाभूत् अथ तत्र कुरुश्रेष्ठ देवकी सर्वदेवता श्रुत्वा नीतं गुरोः पुत्रम् आत्मजाभ्यां सुविस्मिता कृष्णरामो समाश्राव्य पुत्रान् कंसविहिंसितान् स्मरन्ती कृपणं प्राग वैक्लव्यादश्रुलोचना देवक्युवाच समरामा प्रमेयात्मन् कृष्णा योगेश्वरा ईश्वरा वेदाहं वा विश्वसृजामीश्वरा आदिपुरुषौ कालविद्यस्य सत्त्वानां राज्ञामुच्छास्त्रवर्तिनाय
भूमेः पारायमानानाम् अवतीर्णो किलाद्यमे यस्यां शांशांशभागेन विश्वोत्पत्तिं भक्तिलयोदयाः भवन्ति किल विश्वात्मन् तं त्वाध्याहं गतिं गता शिरानृतसुतादाने गुरुना कालचोदितौ अनिन्यतुः पितृस्थानात् गुरवे गुरुदक्षिणा तथा गुरुद्वं कामं युवा योगेश्वरेश्वरो भोजराज हतान् पुत्रान् कामये द्रष्टुमाहृतान् ऋषिरुवाच एवं संजोदितौ मात्रा रामकृष्णश्च भारत सुतलं संविविशुः योगमायामुपाश्रितौ तस्मिन् प्रविष्टा उपलभ्य दैत्यराजे विश्वात्मदेवं सुतरां ततात्मनः तद्दर्शनाय परिप्लुताशयः सद्यः समुत्थायन्नाम सन्वयः तयोः समानीय वरासनं मुदा निविष्टयोः तत्र महात्मनोस्तयोः ददारपादावनिज्य तज्जलं सवृन्द आब्रह्म पुनद्यदम्बुः समर्पयामास ततौ विभूतिभिः महार्गवस्त्राभरणानुलेपनैः ताम्बूलदीपादिभिः स्वगोत्रवित्तात्मसमर्पणेन च स इन्द्रसेनो भगवत्पदाम्बुजं बिभ्रन्मुखः प्रेम विभिन्नया धिया उवाच आनन्दजलाकुलिक्षणः प्रहृष्टरोमानुपगद्गदाक्षरम् बलिरुवाच नमो अनन्ताय बृहते नमः कृष्णाय वेदसे साङ्ख्ययोगवितानाय ब्रह्मणे परमात्मने दर्शनं वां हि भूतानां दुष्प्रापं क्षाप्य दुर्लभं रजस्तव स्वभावानां यन्नः प्राप्तौ यदृच्छया दैत्यदानवगन्धर्वाः सिद्धविद्यादचारणाः यक्षरक्षपिशाचाश्च भूतप्रमतनायकाः विशुद्धसत्त्वधाम्यद्धातैः शास्त्रशरीरिणे नित्यं निबद्धवैरास्ते वयं चान्ये च तादृशाः केचनोदबद्धवैरेण भक्त्या केचन कामतः न तथा सत्त्वसंरब्धासुराः इदमिति प्रायः तव योगेश्वरेश्वर न विदन्त्यपि योगेशा योगमायां कुतो वयं तन्नः प्रसीद निरपेक्ष विमृत्युष्पद पादारविन्ददिशनानि अगृहान्तकूपात् निष्क्रम्य विश्वशरणाद्युपलब्धवृत्तिः शान्तो यतैक उत सर्वसखैश्चरामि शाद्यस्मानीशितव्येष निष्पापान् कुरु न प्रभो पुमान् निष्ठदयादिष्टन् चोदनाया विमुच्यते श्रीभगवानुवाच आसन्मरीचे षट्पुत्रा ऊर्णायां प्रथमेन्तरे देवाकं सजहुर्जहसुर्वीक्ष्य सुतां यबितुम् उद्यतं तेनासुरीम् अघन् योनिम् अधुना वध्यकर्मणा हिरण्यकशिपोः जाता नीतास्ते योगमायया देवक्या उदरे जाता राजन् कंसविहिंसिताः सा तान् शोचत्यामात्मजान् स्वां स्थैमे अध्यासतेऽन्तिके तयेतान् प्रणेष्यामः मातृशोकापनुत्तये ततः शापादिनिर्मुक्ता लोकं यास्यन्ति विज्वराः स्मरोद्गीतः परिष्वङ्गः पतङ्गक्षुत्रभृद्गृणे षडिमे मत्प्रसादेन पुनर्यास्यन्ति सद्गतिम् इत्युक्त्वा तान् समादाय इन्द्रसेनेन पूजितौ पुनर्द्वारवतीमेत्य मातुः पुत्रान् यच्छताम् तान् दृष्ट्वा बालकान् देवी पुत्रस्नेहस्तुतस्तने परिष्वज्याङ्कमारोप्य मूर्ध्नि अजिग्रद् अभीक्ष्णजः अपायस्तनं भीता प्रीता सुतस्पर्शपरिप्लुता मोहिता माया विष्णोः यया सृष्टिः प्रवर्तते पीत्वामृतं पयस्तस्याः पीतशेषं गदावृदः नारायणाङ्गसंस्पर्श प्रतिलब्धात्मदर्शनाः ते नमस्कृत्य गोविन्दं देवकी पितरं बलं विशदां सर्वभूतानां ययुर्धामदिवौकसां तं दृष्ट्वा देवकी देवी वृत आगमन निर्गमं मेने सुविस्मिता मायां कृष्णस्य रचिता नृप एवं विधानि अद्भुतानि कृष्णस्य परमात्मनः वीर्याणि अनन्तवीर्यस्य सन्त्यनन्तानि भारत सूत उवाच य इदम् अनुश्नोति श्रावयेद्वा मुरारेः चरितममृतकीर्तेः वर्णितं व्यासपुत्रे जगदखिलं तद्भक्तसत्कर्णपूरम् भगवति कृतचित्तो याति तत्क्षेमदा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे
वृताग्रजानयनं नाम पञ्चाशीतितमोऽध्यायः। श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः। सर्वत्र गोविन्दनाम सङ्कीर्तनं, गोविन्द गोविन्द। प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।